स्फुटम् ये अन्वय मुखेन एतावता प्रोक्तं व्यतिरेकद्वारेण किं कथि विद्याशंकी बलाशंकी शास्त्रशंकी न सिद्ध्यति। विद्या वेदादि विद्यायां यस्य शंका भवति प्रमाणगत संशयः प्रमाणगत विपर्ययः यस्य भवति तस्य सिद्धिर्न भवति। प्रमाणगत संशयः प्रमेयगत संशयश्च यस्य भवन्ति तस्य सिद्धिर्न भवति। विद्याशंकी मलाशंकी मलः आणवादि मलत्रयं यस्य मम अहं शुद्धः नवा मलेन किंचित आणवं संकोचः भवति यद्वा भिन्नवेद्यप्रथात्वं भवति शुभाशुभवासनामयत्वं भवति ऐश्वर्यं भवति अहंकारः भवति। तो अत्र विषये यः शङ्कालुः आत्मा मलं भवति तेन एवं विधाः संकोचः भवति न वा इति मलाशंकी तस्यापि सिद्धिर्न भवति। शास्त्रशंकी तो ये शास्त्रं प्रमाणं न वा शास्त्र प्रमाणे कश्चित् इदं शास्त्रं प्रमाणम् अपरं वा प्रमाणम् इत्यत्र भ्रान्तः तस्यापि सिद्धिर्न भवति। ये व्यग्रचित्तः हतो जपः संशयात्मा विनश्यति इति तु गीतायां प्रोक्तम्। श्रद्धानः अज्ञश्च श्रद्धानश्च संशयात्मा विनश्यति इति गीतायां भगवता प्रोक्तम्। अत्र प्रसंगः वर्तते विद्याशंकी मलाशंकी शास्त्रशंकी न सिद्ध्यति। शास्त्रशंकी यस्य शास्त्रे विषये शंका शास्त्र प्रामाण्ये यस्य शंका भवति विशेषतया तो अत्र आगमशास्त्रस्य विवेचनं भवति। अत्रैव आगमशास्त्रस्य प्रामाण्ये यस्य शंका स्यात् स न सिद्ध्यति तस्य सिद्धिः न भवति। कथं न भवति? शास्त्रशंकी यस्य प्रमाणं न भवेत् प्रमाणं कस्तस्य कुर्याद् वचनं प्रमाणम्। यः विद्येति शुभकरी वेद विद्या ननु एवं अयं कस्मात् न सिद्ध्येति इत्याशंक्याः। न सिद्ध्यति इति तु वचनम् एव तावत् कथं न सिद्ध्यति इति किमपि अस्य स्पष्टीकार्यम्। शिवो रविः शिवो वह्निः पक्तृत्वात् स पुरोहितः तत्रस्था देवता सर्वा द्योतयन्त्योऽखिलं जगत्। तस्य अस्मिन् अर्धं तु जातम् अर्धं श्वः पूरयिष्यामः। अस्मिन् केवलं 50-60 परिमिताः श्लोकाः सन्ति 32 सप्ताहनिके। योगतन्त्रागम आचार्य द्वितीय वर्षे अस्य पाठ्यक्रमे अस्ति अतएव अस्माभिः अध्येयम्। ओम स्फटिकरजतवर्णं मौक्तिकीम् अक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे दधतमुरगकक्षं चन्द्रचूडं त्रिनेत्रं विविधभूषं दक्षिणामूर्तिमीडे दक्षिणामूर्तये तुभ्यं वटमूलनिवासिने ध्यानैकनिरताङ्गाय नमः पुत्राय शम्भवे। ओम गणेशपटुकस्तुता रतिसहाय कामान्विता स्मरारिवरविष्टरा कुसुमबाणबाणैर्युता अनङ्गकुसुमादिभिः परिवृता च सिद्धैस्त्रिभिः कदम्बवनं यथा त्रिपुरसुन्दरि पातु नः। नित्या षोडशिकारणवः सेतुबन्ध बहुधा किंचित पठ्यते अस्मात्।
त्रिपुरा परमाशक्तिराद्या ज्ञानादितप्रिये। त्रिपुरा परमा शक्ति आद्या ज्ञानादितप्रिये स्थूल सूक्ष्म विभेदेन त्रैलोक्योत्पत्ति मातृका। चतुर्थ श्लोक। पृष्ठ संख्या किमस्ति? पृष्ठ संख्या 245। 35 245 पंचतत्त्वोत्तर द्विशतम्। अच्छा, अस्य सर्वस्य जगतः प्रलयकालस्य अवधिपर्यन्तं हि विनष्टप्राणिनां कर्माणि सूक्ष्मरूपेण अंतर्निगीर्य एकमेव द्वितीयं ब्रह्म तिष्ठति। अत्र केवलं कार्यब्रह्म एव तावत् प्रतिपादितं। यतो उपास्य ब्रह्म कार्यब्रह्म एव भवति। उपास्य ब्रह्म कार्यब्रह्म एव भवति। उपासनार्शितो धर्मः जाते ब्रह्मणि वर्तते, जात ब्रह्म कार्यब्रह्म एव भवति। तो प्रलयपर्यन्तं सर्वेषां प्राणिनां भूतसमुदायः तस्मिन् निगृहीतं भवति। विनष्टप्राणिनां कर्माणि सूक्ष्मरूपेण, ये मीमांसकमतम् एतत्, अन्तर्निगीर्य एकमेवाद्वितीयं ब्रह्म तिष्ठति। तत्परिपाकवैचित्र्यवशादेव हि तत्परिपाकग्रामीण प्राणिनां भूतसमुदायस्य कर्म परिपाकवैचित्र्यात् वशाद् एव हि सुशिक्षादिरूपा ब्रह्मशक्तिः पूर्वम् अव्यक्ततया स्थितापि तदा व्यक्तिः भवति। आद्याशक्तिः, आद्या तर्हि एव आद्याशक्तिः। त्रिपुरा परमाशक्ति आद्या सेयमेय त्रिपुराख्या परमाशक्ति सृष्टिराद्या प्रथमा कारणभूता इति तावत्। तत्र प्रोक्तम् अस्मिन् नित्यापि सा जगन्मूर्तिः किं वर्तते चण्डी रात्रिसूक्ते दिवाकरमहाभाग। नित्यापि सा जगन्मूर्तिः उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते। तथापि सा ब्रह्मशक्ति पूर्णम् अव्यक्ततया स्थिता अपि तदा व्यक्ति भवति, व्यक्ता इति नामधेया भवति। सेयमेव परमाशक्तिः सृष्टिराद्या परमा कारणभूता। ततोऽपि आद्यं यद् परं ब्रह्मास्ति तथापि प्रलय प्रथमक्षणमारभ्य तच्चरमक्षणपर्यन्तं विद्यमानमपि न सृष्टिक्षमम् आसीत्। सा शक्तिः आद्या कारणभूता शक्तिः यद्यपि परम ब्रह्म तस्मात् तस्याः पूर्वं ब्रह्म आसीत् और तदनन्तरम् अपि भवति, किन्तु तत् स्वयं ब्रह्म तत् किं सृष्ट्यादिषु समर्थः न भवति। इयं तु सुशिक्षादिरूपा शक्तिः स्वयं व्यक्ता सती उत्तरोत्तर सृष्टिं व्यधात् इति आशयेन अस्या एव आद्यत्वेन व्यपदेशः कृतः। सा आद्या शक्तिः त्रिपुरा परमा शक्तिः आद्या ज्ञानादितः प्रिये। आद्या ज्ञानात् कस्मात् आद्या इयमेव हि इयं च शक्ति रूपापि निर्विषयक चिन्मात्र भवत्वात् तदरूपा अपि भवति। इयमेव हि ज्ञेय ज्ञात्रादि त्रिपुटी कल्पना क्षमा इत्यत उक्तं ज्ञानादिता। ज्ञान ज्ञात्र ज्ञेय त्रिपुटीता इत्यर्थः। ज्ञानादिता अतएव त्रिभ्यः पुरा इति व्युत्पत्ति ध्वननाय त्रिपुरा शब्देन विशेष्य निर्देशः। अत्र त्रिपुरा इति पदस्य पुनः ज्ञान ज्ञात्र ज्ञेय इत्यादि त्रिपुटी कल्पनक्षमाः त्रिश्रीणां कल्पने सामर्थ्यात् सा त्रिपुरा इति नामधेया भवति। अतएव त्रिभ्यः पुरा मौध्वनि आयाति। अतएव त्रिभ्यः पुरा इति व्युत्पत्तिध्वननाय त्रिपुरा पदेन विशेष्य निर्देश ज्ञानेति भिन्नं पदं त्रिपुरायाः विशेषणम्।
ज्ञानरूपा इति तदर्थः। आदित इत्यस्य सर्वादिभूतात् ब्रह्मणः सकाशात् इत्यर्थः इति तु केचित्। अत्र ये शंकरमतानुसारी आगमार्थम इच्छन्ति तेभ्यः तुरीयाकापित्वं दुरधिगमनिस्सीम महिमा महामाया विश्वं भ्रमयति यद्वा महामाया विश्वं भ्रमयति परब्रह्म महिषी इति एव अर्थः। तुरीय शक्ति परो अर्थः तेभ्यः स्वीक्रियते। अन्ये तु शैवागमिनाः शिव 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 अविनाभावभूता शक्तिः इत्येव स्वीक्रियते। सा इयं शक्तिः सृक्ष्यमाण सूक्ष्मत्रैलोक्यस्थूलत्रैलोक्योरुत्पत्तौ मातृका माता तज्जनिका इति यावत्। केचित्तु त्रैलोक्यं विद्याकूटत्रयं तदुपपादिका मातृका स्थूल सूक्ष्म भेदेन वैखरी मध्यमादि भेदेन द्विधा ज्ञानादितो हकार रूप शिवा जाता इत्यर्थ आहुः। केचित् आगमिकाः ते विद्याकूटत्रयं ककारादि प्रथमकूट वाग्भवकूटात् वैखरी और मध्यमकूटात् मध्यमा और शक्तिकूटात् पश्यन्ति और तुरीयकूटात् पराम्बा इति सादाख्या कला इति द्विविधा ज्ञानादितो हकार रूप शिवा जाता इत्याहुः। ननु प्रलय काले अनुपलभ्यमानयोस्त्रैलोक्ययोरुत्पत्तिर्न न संभवति। संभवे वा शशशृङ्गादेरपि तथात्व विशेषात् उत्पत्त्या आपत्तिः रित्यताः कवलीकृत निशेष ग्राम रूपिणी। प्रलय काले त्रैलोक्यस्य अनुपलभ्यमानयोः प्रलये यद् उत्पत्तिः एतेषां मते प्रलय काले नवशिष्यते तदनन्तरम् एतेषाम् उत्पत्तिर्न भवति। वेदे तु सूर्याचन्द्रमसौ धाता यथा पूर्वम् अकल्पयत्। तत्र यथा पूर्वकाले यदि एतेषां प्रलय काले शब्द ब्रह्मावच्छिन्न चैतन्यात्मकस्य शब्दस्य और शब्दात्मना अवस्थाने सति तदनन्तरम् अर्थात्मना किं भवति शब्द इति चेत् नादः प्रभवात् प्रत्यक्षानुमानाभ्याम् इंद्रादिपदानाम् और जागृदादि पद इंद्रादि शब्दानां तत्र स्थितिः भवति। तदनन्तरं बीजरूपेण यदानीं सृष्टिकाले आसन्ने सृष्टिकाले सम्पूर्णं यथा पूर्वम् अकल्पते पुनः सृष्टिर्भवति। यदि प्रलयकाले एतेषां स्थितिर्नास्ति तदनन्तरम् येषाम् उत्पत्तिः न संभवति। यदि संभवेत् चेत् शशशृङ्गादैरपि तथात्वविशेषात् उत्पत्त्यापत्तिरित्याह। तो यदि एतेषाम् उत्पत्तिर्न वादी शङ्कां करोति। यदि प्रलयकाले यतो हि अनुपलब्धं तदनन्तरं सृष्टिकाले एतेषां सृष्टिः युक्तिसङ्गतं नास्ति कथं यदि एतेषां भूरादिलोकानाम् उत्पत्तिर्भवति तर्हि शशशृङ्गादीनामपि उत्पत्तिः कथं न स्यात्। तो अस्य उत्पत्त्युत्तरम् एवं भवति कवलीकृत निःशेष तत्त्वग्रामरूपिणी। प्रलयकाले कवलीकृता निगीर्णा निःशेषास्तत्त्वग्रामाः 37 तत्त्वसमूहाः येन तादृशस्वरूपवती ततश्च सूक्ष्मरूपेण स्वान्तस्थितमेव विश्वं सृष्टिकाले प्रकटयति स्फारयति उन्मीलयति। यत् सृष्टिः यत् अत्र तन्न भवति यत् दण्डचक्र मृत्तिका इत्यादिभिः कुलालः यथा घटं निर्माति तद्वत् न भवति। यत् 37 प्रलयकाले सम्पूर्णं तत्त्वग्रामं कवलीकृत्य स्वस्मिन् प्रविलाप्य और निगीर्ण निशेष तत्त्वग्रामः 37 तत्त्वग्रामं स्वस्मिन् निगीलति। तेन तादृशस्वरूपवती सृष्टिकाले समायाति सूक्ष्मरूपेण स्वान्तस्थितम् एव विश्वं सृष्टिकाले प्रकटयति। तत्र ऊर्णनाभिदृष्टान्तः वेदेषु दीयते। तत् यद्यपि शिवानन्द किं सोमानन्दपादैः तत् असत्कृतं तथापि अस्य किञ्चित् अत्रापि सुवचं वर्तते। अस्य संगतिः सुष्ठु लगति। येन तादृशस्वरूपवती ततश्च सूक्ष्मरूपेण स्वान्तस्थितमेव विश्वं
सृष्टिकाले प्रकटयति नान्यत् तदुक्तं भगवता वसिष्ठेन यथान्दान्तर्जले बहिर्सर्वास्तीदं तथात्मनि फलपत्रलता पुष्पशाखविटपमूलवान् वृक्षबीजे यथा वृक्षस् तथेदं ब्रह्मणि स्मृतम् इदं जगत् यथा वटवृक्षे अस्य वटधान्यकणिकान्यायः इति नाम भवति। वटधान्यकणिकायां यथा वृक्षः निगूढं निगृहीतं भवति सम्पूर्णं वृक्षं पत्र फलपत्रलता पुष्पशाख इत्यादि महान् वटवृक्षः एकस्मिन् वटधान्यकणिकायां निगृहीतं भवति। तद्वत् सम्पूर्णं संसारवृक्षं संसृतिः षट्त्रिंशत् तत्त्वात्मकं प्रपञ्चं ब्रह्मणि स्थितम्। तथा च फलवशेन शशशृङ्गादेः संस्काररूपेण अपि असत्त्वकल्पनया न तदुत्पत्तिप्रसंग इति भावः। तो इति असत्त्वकल्पनया शशशृङ्गादीनां तत्र संस्काररूपेण अपि असत्त्वकल्पना तेषां संस्काररूपेण अपि असत्त्वं यद्यपि अत्र किञ्चित् मुख्यात् आगमशास्त्रात् भेदः वर्तते। काश्मीरिकाणाम् आगमात् कः सद्भावविशेषः भवति गगनकुसुमात् कुसुमस्य इति ब्रुवाणाः आगमिकाः अत्र न स्वीक्रियन्ते। तत्र सद्भावः इति पदेन न्यायशास्त्रे यत् स्वीक्रियते यद् गृह्यते तदैव इहापि योजनीयं। तथा च फलवशेन शशशृङ्गादेः यथा वन्ध्यापुत्रः न तत्त्वेन मायया वापि जायते। वन्ध्यापुत्रस्य कश्चित् केवलं वस्तुगत्या अपि न भवति। वन्ध्यापुत्रः न तत्त्वतः वन्ध्यापुत्रः भवति न वा? न भवति। वन्ध्यापुत्रः नास्ति किमपि, न तु जायते न तु नास्ति। मायया कश्चित् यथा ये ऐन्द्रजालिकाः ये घटपटादीन् निर्मातुं शक्नुवन्ति मायया, तो तेपि माययापि वन्ध्यापुत्रं निर्मातुं न शक्नुवन्ति, यतोहि नैव भवति असद्भावः गन्ध। तद्वद् फलवशेन शशशृङ्गादेः संस्काररूपेण अपि असत्त्वकल्पनया न तदुत्पत्तिप्रसंग इति भावः। तो जगतः यत् उत्पत्ति भवता आशंक्यते और प्रलय काले अवस्तुभूतत्वात् तस्य यदि उत्पत्तिर्भवति तो तर्हि शशशृङ्गादीनामपि उत्पत्तिः कथं न स्यात्। एवमेव अत्र अस्य समाधानं क्रियते यत् तत्र एकान्ततः विश्वस्य सद्भावः न भवति कारणावस्थायां। वटधान्यकणिका न्यायेन वटवृक्षे तद् कारणब्रह्मणि यद्वा कारणब्रह्मणि सृष्टिबीजं संसृतिबीज अत्र आगमिकत्वात् षट्त्रिंशत् तत्त्वात्मकम् एव विश्वम् इति मन्यते। तत्रापि तन्त्रालोके यत् प्रोक्तं योगी त्यजति मेदिनी पदम् आगतं न वा? मेदिनी इति शब्दः पृथ्वीपरः तत्त्वदृशा आगमिकानां मते एकस्मिन् तत्त्वे पृथिव्यादितत्त्वेषु अन्येषां 35 तत्त्वानाम् अपि अन्तर्भावः भवति। 35 तत्त्वान् आहत्य विश्वम् इति नाम कुर्वन्ति आगमिकाः। अतएव त्यजति मेदिनीम् इति पदेन विश्वोत्तीर्णः जायते इति अर्थः सुसंगतं भवति। ननु निखिलं विश्वं कवलयन्त्याः शक्तेरपि सूक्ष्माकारेण परिशिव एव निलीनतया सशक्तिकजगत्कारणत्वेन अभ्युपगन्तव्येन परेणैव उपपत्तेः किमन्तर्गणुना शक्तिकल्पना इति तद्धेतोरेवास्तु तद्धेतुत्वं किं तेन इति न्यायवृद्धेन इत्यतः। अपरा शंका भवति कि विश्वं कवलयन्त्या शक्तेरपि ये अत्र किं भवति ये अनवस्था सदृशः कश्चित् दोषः भवति यत् शक्तिः विश्वं निगिरति आत्मसात् करोति। सा च शक्तिः शिवे सूक्ष्मतया निलीना भवति, शिवे निलीना भवति परमेश्वरे परशिवे। तो शक्तिजगत्कारणत्वं किमर्थं कल्पनीयं? साक्षात् शिवस्यैव तावत् जगत्कर्तृत्वं कथं न स्यात्? अंतर्गडुः भवति, अंतर्गडुः एका भवति अजादीनाम् अजस्तनी अजः
ये अन्तर्गणोः अस्यापि गोइटर् इति आङ्ग्लभाषायां कथ्यते। गोइटर् तो तस्य कश्चित् महत्त्वं नास्ति, कश्चित् उपयोगः अपि नास्ति। शक्तिकल्पना अन्तर्गणो एव। तद्धेतोरेवास्तु तद्धेतुत्वम्। यदि तद्धेतु शक्तेरपि यः हेतुः परम शिवः तस्यैव हेतुत्वं कथं न स्यात्। तस्यां परिणतायां तु न कश्चित् परयिष्यते। तस्यां शक्तेः परिणतायां तु न कश्चित् पर, तस्मात् परतरम् अन्यत् किमपि नास्ति। तु शब्दः पूर्वपक्षव्यावर्तकः आवश्यकत्वव्यञ्जकश्च। शक्तिपरिणामकल्पनस्य आवश्यकत्वेन तत एवोपपत्तेः प्रत्युत परशिवकल्पनमेव व्यर्थत्वात् न इष्यत इत्यर्थः। अयं भावः औपनिषदानां पक्षस्तु परस्य चिद्रूपस्य ब्रह्मणः शक्तिः मायाख्या सा च जड एव। माया अत्र प्रकृतिः जड ईक्षते ऋणाशब्दम् इत्यादिवत् अशब्दं सैव च जगतः परिणामी उपादानम्। परं ब्रह्म तु विवर्तोपादानम्। अतएव जगतोपि मायिकत्वात् जडत्वं मिथ्यात्वं च अद्वैतश्रुतयस्तु पारमार्थिक व्यक्तिरेक एव इत्येवं परा सर्वं ब्रह्मेति समानाधिकरण्यं तु बाधायाम् इत्यादिः। अद्वैत पक्षः अधिगतम्। परं ब्रह्म विवर्तोपादानम्, शक्तिः परिणाम्योपादानम्। शक्ति माया शक्तिः जड़ रूपा किं वर्तते अशब्दं प्रधानं प्रधानदृश्या प्रधानः जगदाद्याकारेण परिणमति। ब्रह्म तु विवर्तोपादानम्। तत्व अतत्वतो अन्यथा परिणामः विवर्तः। ब्रह्म विवर्तोपादानम्। अतएव जगतोपि मायिकत्वात् जडत्वं मिथ्यात्वं च। ब्रह्मणि विकारः न भवति। यत्र विकारित्वं नास्ति तत्र परिणाम ब्रह्म एव स्वयं न परिणमति जगदाकारेण, किन्तु अचैतनं प्रधानं स्वात्मानं परिणमति। तो परिणामी उपादानं माया ब्रह्मणः शक्तिः और ब्रह्म विवर्तोपादानम्। अतएव जगतः यतो हि माया अपि मायिकम्, अतएव जगतः मायिकत्वम् और जाड्यत्वम्। मायिकत्वात् जडत्वं मिथ्यात्वं च। वेदान्तिनः ये बुद्ध्यादीनामपि परप्रकाश्यत्वात् जडत्वमेव तावत् स्वीकुर्वन्ति। मायिकत्वं च। मायिकत्वम् अत्र मायायाः परिणामी उपादान कारणात् मायित्वं। तत्र इन्द्रजालादिवत् मायिकत्वं नास्ति। तन्नास्ति। केचन द्वैतवादिनः अत्र भ्रान्ताः सन्ति। तो मायिकत्वात् जडत्वं मिथ्यात्वं च। तत्र मिथ्यात्वम् अपि पञ्चविधः परिभाष्यते। मिथ्यात्वम् अद्वैतश्रुतयस्तु पारमार्थिक व्यक्तिः एक एव इत्यं पराः। पारमार्थिक विधिष्ठानभूत चैतन्यम् एक एव, तस्मिन् सद्वितीयत्वं नास्ति। यत्किमपि तद्व्यतिरिक्तं यत्किमपि वर्तते तत् कृतकं नश्वरं मायिकं कल्पितम् आरोपितं तत्तत् अधिकारितारतम्येन अस्य अध्यासस्य एवं विधः ऊहा भवति। सर्वं ब्रह्म इति समानाधिकरण्यं तु बाधायाम् इत्यादिः। तद्व्यतिरिक्तस्य बाधिते सति समानाधिकरण्येन सर्वं ब्रह्म इति। सर्वं नाम सर्वत्वं तत्र प्रतियोगित्वाभावात् सर्वं ब्रह्म एकमेव द्वितीयत्वात् सर्वं ब्रह्म एव। तद्व्यतिरिक्तं किमपि नास्ति। तत्र सर्वत्वं यद् ब्रह्मणः सर्वत्वम् इति विशेषणं भवति तत् अस्य प्रतियोगित्वेन नास्ति। बाधायाम् एतावत् ये इत्येव अद्वैतवादिनाम् अद्वैतिनाम् अर्थः। तान्त्रिकानां पक्षस्तु परचिन्निष्ठा या चित्शक्तिः औपनिषदानाम् अपि सम्मता। ये उपनिषदानाम् अपि सम्मताः उपनिषत्स्वपि वर्तते। तल्वकार उपनिषद इत्यादौ
अभिसम्बदाः सैव अनन्तरूपत्वात् माया इत्युच्यते। मायां तु प्रकृतिं विद्धि मायिनं तु महेश्वरम् इत्यादि परास्य शक्तिर्विधैव श्रूयते स्वाभाविकी ज्ञानबलक्रिया च इत्यादिवत् तत्रापि माया च विद्या च स्वयमेव भवति इत्यादि श्रुतेः। तत्परिणाम एव प्रपञ्चः। अत्र मायादृशा परिणामित्वम् अपि सुसङ्गतम्। ब्रह्मदृशा परिणामित्वं नास्ति, ब्रह्मणि परिणामित्वाभावात्। माया च ब्रह्मणि विवर्तत्वात् ब्रह्मविवर्तत्वात् ब्रह्मणि कल्पितम् एव तावत् प्रपञ्चः। तत्परिणाम एव प्रपञ्च अतएव च चिद्रूपः तद्विलासः प्रपञ्चोऽयम् इति ज्ञानवासिष्ठात्। ज्ञानवसिष्ठे चिद्विलासः चितिशक्तिरेव जगदाकारेण स्फुरति इति ज्ञानवसिष्ठे वसिष्ठ महारामायणे अस्मिन् योगवासिष्ठे लिखितम्। अतएव च सत्योऽपि जगतः सत्तापि वर्तते। कथं यत् ब्रह्मणः सत्तया तत्र सान्निध्येन संसर्गाध्यासेन ब्रह्मणि अपि सत्ता प्रतीयते। प्रातिभासिकी वा स्यात् व्यावहारिकी वा स्यात्, किन्तु सत्ता ससत्ताकत्वं यावत् ब्रह्मणापि वर्तते। निस्सत्ताकत्वं प्रपञ्चस्य निस्सत्ताकत्वं न भवति वन्द्यापुत्रादिवत्। तर्हि अत्यन्ताभावप्रतियोगित्वम् अपि मिथ्यात्वं भवति। सत्योपि सर्वं ब्रह्मेति सामान्याधिकरण्यस्य अत्यन्ताभेदे एव स्वारस्यात् न चाद्वैतश्रुति विरोधः। अनया अद्वैतश्रुति इत्यनेन विरोधः अपि न आयाति। और यद्वा विरोधापादकस्य एकस्य भेदस्यैव मिथ्यात्व अंगीकारात् इत्याह। विरोधापादकस्य एकस्य भेदस्यैव मिथ्यात्व अंगीकारात् प्रकृतिश्च प्रतिज्ञादृष्टान्तानुपरोधात् आत्मकृतेः परिणामात्। ये अधिकरणं वर्तते। प्रकृतिश्च प्रतिज्ञादृष्टान्तानुपरोधात् आत्मकृतेः परिणामात् तदन्यत्वम् आरम्भण शब्दादिभ्य इत्यादि वैयासिक्यसूत्राणाम् अस्मिन्नेव अर्थे स्वरस इति स्पष्टमेव। तो तर्हि श्रीमद्भागवते यत्र त्रिसर्गो मृषा अस्य अर्थः श्रीधर स्वामिना कृतं। मृषा सत्यम् अपि असत्यम् अपि सत्यवत् भासते। असत्यम् अपि सत्यवत् भासते अर्थात् अस्मिन् किं भवति एकान्ततः किं बन्ध्यापुत्रादिवत् अस्य असत्ता नास्ति। सत् मिथ्यापि सत्यवत् भासते। एवं च पक्षद्वयेपि प्रपञ्चकारणतया शक्तिरावश्यकत्वे परशिव एव अन्तर्गतत्वात् नौपनिषदैः कल्प्यः। तो शक्तिरावश्यकते, शक्तेः एव जगज्जन्मादि हेतुत्वं भवति। यद्वा शक्तिविशिष्टस्य सदादिविशिष्टस्य एव ब्रह्मण एव जगज्जन्मादि हेतुत्वं भवति। अतएव शक्तिः उपनिषत् दृशा अपि शक्तेः परमशिवस्य एव जगत्कर्तृत्वं शक्तेः अन्तर्गतत्वात् परमशिव एव अन्तर्गतत्वात् नौपनिषदैः परिकल्प्य। पुरायवादिना प्रत्याक्षिप्तं किम् अनेन अन्तर्गतु इति कल्पनया न हि घटं प्रति परिणामी मृत्तिकापेक्षा विवर्तरूपं किञ्चित् कारणान्तरम् उपलभामहे। घटस्य मृत्तिकापेक्षया कश्चित् अन्यत् कश्चित् परिणामित्वं किञ्चित् कारणान्तरं वयं न उपलभामहे। कुम्भकारः तस्य मृत्तिकाम् उपमृदनाति, तस्य दण्डचक्रचालनादिभिः घटं निर्माति। तो यथा क्व आसीत्, ये कस्मिन् तन्त्रसारे आसीत्, पृष्ठकटी पादचालनादिवत् क्रियाते तस्य किं भवति, अधमरण्यस्य इव प्रतिभुवः अधमरण्यस्य इव प्रतिभुवः तत्र वेदान्तिना न स्वीकुर्वन्ति। प्रतिभुवः यदि कश्चित् नॉमिनी इति पदवाच्यः भवति,
हाँ, नामिनी। नामिनी यः ऋणं दापयति अन्येभ्यः, यः अधमर्ण्यः स यः ऋणं करोति स अधमर्ण्यः, येन दापयते स प्रतिभुवः। तो प्रतिभुवः अधमर्ण्यः न भवति, भवति वा? न भवति। न भवति। तो कुलालस्थानीयः, कुलालस्थानीयः कुलालस्थानीयः प्रतिभुः सर्वकर्तुः परमेश्वरस्य प्रतिभुः वर्तते। तो यथा अधमर्ण्यस्य प्रतिभुः अधमर्ण्यः न भवति, एवं सर्वकर्तुः परमेश्वरस्य कुलालादीनां कटी पृष्ठ शिरः कटी पृष्ठादि चालनेनैव तस्य कर्तृत्वं न आयाति। अतएव कर्तृत्वं सर्वकर्तृत्वं परमेश्वरस्य एव इति एतावता साधितम्। ये क्व साधितम् आसीत्? महार्थमञ्जरी नहीं, महार्थमञ्जर्यां वा तंत्रसारे? तन्त्रसारे वर्तते। तंत्रसारे। तो तद्वद् इहापि नहि घटं प्रति परिणामी मृत्तिकापेक्षया वर्तरूपं किञ्चित् कारणान्तरम् उलभामहे। घटादि स्पष्टं घटादि घटकुम्भकारः मृत्तिकां बध्नाति, तेन घटं निर्माति। तत्र अन्यत् कश्चित् कारणान्तरं न वयं पश्यामः। अत एव एकविज्ञानेन सर्वविज्ञानं प्रतिज्ञाय यथा साम्येकेन वृत्तिप्रत्ययेन विज्ञानेन इत्यादि दृष्टान्तप्रदर्शनं श्रुतिषु उपपद्यत। एतेषां मार्गमपि श्रुतिसम्मतं। ये यत् शक्तिः चित् शक्तिः संवित् शक्ति एव जगदं स्वान्तः अन्तःस्थितं जगत् बहिरुन्मीलयति, अस्य स्फुरत्तावादः। तत् केचित् अस्य अंशरूपेण केन गौडपादाचार्येण भगवता अपि स्वीकृतम्। अलात शांति प्रकरणे संवित् शक्तेः स्पन्दनम् एव तावत् सम्पूर्णं यत् ऋजुकुटल आकृतयः सन्ति तासाम् एव नाम जगत् आकृतीनां। तो तत्सर्वं संवित् शक्तिरेव बहिस्पन्दमानाः। तत्र स्पन्दः प्रतिष्ठितः यद्वा हन्तानन्तस्फुरत्ता जयति जगिति सा शाङ्करी स्पन्दशक्तिः इति यत् भगवता प्रोक्तं, तत् शाङ्करी स्पन्दशक्तिः एव तावत् जगतः जगज्जन्मादिहेतुः। अतएव नास्ति अत्र अन्तर्गणुकल्पना। शोभनम्। परो हि शक्तिरहितः शक्तः कर्तुं न किंचन, शक्तस्तु परमेशानि शक्त्या युक्तो यदा भवेत्। ये अत्र तस्माकम् आचार्यैः प्रोक्तं शिवः शक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेत्, यदि शक्त्या युक्तः न चेदेवं शक्तः न खलु कुशलः स्पन्दितुमपि। शक्त्या युक्तः स स्पन्दितुमपि न कुशलः न समर्थः। यदि शक्त्या युक्तः तर्हि एव स प्रभवितुं शक्तः। परो हि शक्तिरहितः शक्तः कर्तुं न किंचन। शक्तिमान् शक्तिरहितः किमपि कर्तुं न शक्ष्यति न शक्नोति। शक्तस्तु परमेशानि शक्त्या युक्तो यदा भवेत्। यतो हि शक्तः शक्तिमान् शक्त्या सदैव युक्तः। शक्तिश्च अविनाभावभूता परमेश्वरेण। शक्तिः शक्तिमान् अनयोर्भेदः नास्ति। अतएव यत् जगज्जन्मादि या पंचकृत्य इत्यादिकं तत्सर्वं शिव शक्ति संपृक्तस्य शक्तिमतः एव प्रभावात् भवति। न वयं शक्ति व्यसनितया कल्पयामः। ये कदाचित् ये कथ्यते यस्य किं सेतुबन्धकारः कदाचित् कश्चित् सेतुबन्धकारम् आक्षेपेत् चेत् कि त्वया शक्तिव्यसनिता, यत् शक्ति उपासकाः भवन्तः अतएव एवं भवता कल्प्यते, तो तत्वयं शक्तिव्यसनितया न कल्पयामः, अपि तु क्षित्यादि प्रपञ्चस्य कार्यत्वेन कारणमन्तरेण तदयोगात्। यो वयं शक्ति उपासका स्मः तर्हि अस्माभिः एवं कल्प्यते सिद्धान्तः, यत् अन्यथा कल्प्यते सिद्धान्तं विहाय, तन्न
किन्तु क्षित्यादिप्रपञ्चस्य क्षित्यादिशिवान्तस्य प्रपञ्चस्य कार्यत्वेन क्षित्यादिप्रपञ्चस्य कार्यं कार्यरूपप्रपञ्चस्य कारणमन्तरेण तत्र कारणव्यतिरिक्तं शक्तिव्यतिरिक्तं कस्यापि अन्यस्य कारणत्वं वयं न उत्पत्स्यामः। स्वेच्छया स्वभित्तौ विश्वम् उन्मीलयति इति तान्त्रिकाः आगमिकाः। तार्किकापि क्षित्यादेः सर्वकृतत्वं कार्यतया एव अनुमिमते क्षित्यादेः सकर्तृकत्वं क्षित्यादिः पृथिव्यादीनां कश्चित् कर्ता तो भविष्यति यतो हि कार्यं किं तर्कसंग्रहे किं वर्तते तत्र गन्धवती पृथ्वी सा च द्विरूपा कार्यरूपा कारणरूपा च इति वर्तते तर्कसंग्रहे। एवमेव वर्तते। तार्किकापि क्षित्यादेः सकर्तृत्वं कार्यतया एव अनुमिमते। औपनिषदानामपि अयमेव अर्थः सम्मतः यदाहुर्भूतपञ्चकविशेषे विद्यारण्य श्रीपादा निस्तत्वा कार्यगम्या स शक्तिर्मायाग्निशक्तिवत् न हि शक्तिं क्वचित् शक्तिः न हि शक्तिं क्वचित् कश्चित् बुध्यते कार्यतः पुरा। माया अग्निशक्तिवत् निस्तत्वा कार्यगम्या अग्नि दाहकत्वं प्रकाशकत्वं तत् अग्नि इत्यस्मात् भिन्नं नास्ति। तद्वत् शक्तिः माया अग्निशक्तिवत् कार्यगम्या अस्ति। जगत् पृथिव्यादि वर्तते तस् कश्चित् कार्यं वर्तते कार्यत्वे सति कारणत्वम् अपि भविष्यति। एवं शक्तिः कार्येण अनुमीयते न हि शक्तं क्वचित् कश्चित् बुध्यते कार्यतः पुरा। कार्यतः कार्यात् पूर्वं शक्तिः कश्चित् क्वचित् कश्चित् पुरा अस्मात् पूर्वं न बुध्यते केनापि न ज्ञायते इति इत्यस्मादग्रे श्वः विचारयिष्यामः। देवी भागवते शक्ति करोति ब्रह्मांडं सा वै पालयते अखिलम् इच्छया संहरत्येषा जगदेतच्चराचरं। न विष्णु न हरः शक्रो न ब्रह्मा न च पावक न सूर्यो वर्णः शक्ताः स्वे स्वे कार्ये कथंचन तथा युक्ता हि कुर्वन्ति स्वानि कार्याणि ते सुराः कारणं सैव कार्येषु प्रत्यक्षेणावगम्यते इत्यादि रीत्या ये श्रीमद्देवी भागवती भी प्रोक्तम्। अर्थात ये आगमी ये बहु अर्थांतरूह वृथा पांडित्यम अत्र न शंकनीय। श्रुति स्मृति पुराणा और तदनंतरम आगम। एक पुराणम प्रोक्तम पुरा श्रुति प्रोक्ता तदनंतरम स्मृति यद्वा न्यायशास्त्रादिकम तच्च स्मार्तेषु एव अंतर्भावः न्यायादीनां तदनंतरम स्मार्त प्रस्थान न्याय प्रस्थानम उपस्थापितं तदनंतरम पुराणादिभ्यः अस्य समन्वयः कृतं देवी भागवतात् तदनन्तरम् आगमशास्त्र आगमवाक्यं प्रस्तौति चिति स्वतंत्रा विश्वसिद्ध हेतुः इति शक्तिसूत्रं च। पुराणेतिहास पश्चात् आगमशास्त्र। नैवं शक्ति कारणतावादिनम् अस्माभिः परशिवस्य अकल्पने कार्यत्वानुपपत्तेः अपरिक्षयोस्ति। शक्तिकारणवादिनां वयं शक्तिकारणवादिनः यदुचितिः स्वतंत्रा अपि परमेश्वरेण प्रेरिता शक्तिः स्वकार्ये प्रवृत्ता न भवति। एकान्ततः शाक्ताः सन्ति ये शक्तिम् एव जगतः उत्पत्त्यादि कारणम् इच्छन्ति तेभ्यः शक्ति केनापि न प्रेर्यते। स्वतंत्रा नाम स्वतंत्रा भवति क्षणचलितयोर्भ्रूलतिकयोः। ते धाता हरिरवति रुद्रक्षपयति तिरस्कुरन् एतत् सोमविरपुरीशस्थिरयति सदा पूर्वः सर्वं किमस्ति सदा पूर्वः सर्वं तदिदं गृह्णाति च शिवः तवाज्ञामालम्ब्य क्षणचलितयो भ्रूलतिकयो इत्येव स्वातन्त्र्यम्। शक्तिश्च पुनः केनापि अप्रेरितेन शक्तिः केनापि न प्रेर्यते। शक्तिश्च स्वरसतोपि यथा कश्चित् बालकः विश्वक्रीडनं
क्रीडन लीला विनोदनोत्सुकाः तद्वत् भगवती भवति और तत्र केना भगवती केना विन प्रेर्यते तया प्रेरिताः ये पंचदेवता जगज्जनमादि पंचकृत्येषु प्रवृत्ताः भवन्ति। अतएव शक्तिकारणवादं सर्वादो ब्रह्मकारणवादः तच्च निर्दुष्टं। शक्तिकारणवादे शिवस्य शक्तेः कारणत्वे यत् अन्तर्गडु इत्यादिवत् वैयर्थ्यं यथा शङ्कितं वादिना तन्निरस्तं। तदनन्तरम् इदानीं स्वपक्षः देवी भागवतादिभ्यः प्रमाणं पुरस्कृत्य तदनन्तरं स्वमतं चितिः स्वतन्त्रा विश्वसिद्धिहेतुः इत्यादि भी स्वमतं शक्तिकारणवादं प्रस्तुतम्। ओम मुद्दाम काम परमार्थ सरोज षण्ड चंड द्युति द्युतिमुपासित षट्प्रकारां मोहद्वीपेन्द्र कदनोद्यत बोध सिंह लीला गुहां भगवतीं त्रिपुरां नमामि। नारायण प्रणम्यन्ते स्वामीजी। ये दिवाकर महाभागा जी स्वामीजी। ये बहुधा पंचांगम निर्मीयते किम निर्मितम नहीं अस्माकं पंचांगम देवी मान पंचांगम देवी पंचांग मानं मया निर्मितम्